सर्वेभ्यः राम राम राम। मन्ये ध्वनिः श्रूयते इति। पाणिनीय धातुपाठस्य सम्प्रयोगबोधनम् इत्यत्र सर्वेषां स्वागतम्। अद्य चतुर्थः पाठः। मङ्गलश्लोकान् पठामः। ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माभिः एतावत्पर्यन्तं धातुपाठस्य सम्प्रयोगबोधे तावत् गणस्य स्थानं दृष्टं। यदि यस्मिन् कस्मिंश्चित् गणे यदि कश्चित् धातुः पठितः तर्हि तस्य मुख्यं प्रयोजनं कुत्र भवति, सार्वधातुकलकारेषु भवति इति दृष्टम्। पदव्यवस्था कथं भवति इति चिन्तितम् अस्माभिः। तत्र आत्मनेपदं कथं भवति, यत्र यत्र धातुः अनुदात्तेत् भवति तथैव अथवा ङित्वा भवति तर्हि तत्र तस्मात् धातोः आत्मनेपदं भवति इति दृष्टं गतदिवसे। इदानीं परस्मैपदं कदा भवति इति विषयं पश्यामः। शेषात् कर्तरि परस्मैपदम् इति सूत्रम्। शेषात् कर्तरि परस्मैपदम् इति सूत्रम्। शेषात् तत्र अष्टाध्यायी मध्ये प्रथमाध्यायस्य तृतीयपादस्य अयं विषयः। धातुभ्यः कदा परस्मैपदं भवति, धातुभ्यः कदा आत्मनेपदं भवति इति विषयः तत्र वर्णितः वर्तते। तत्र यदि कश्चन उपसर्गयोगः भवति यस्य कस्यचित् धातोः तदा तस्मात् उपसर्गविशिष्टात् धातोः आत्मनेपदं क्वचित् परस्मैपदम् इत्येवं कृत्वा तत्र नियमाः वर्णिताः सन्ति। तेभ्यः सर्वेभ्यः यदा अन्यत्र नाम इतरत् भवति अथवा इत्युक्ते यदा आत्मनेपदस्य नियमाः यत्र न सङ्घटन्ते तत्र स शेषभूतः भवति। That which is not included in any of the sutras of the Atmanepada Vidhanam. So those dhatus are considered to be as sheshas. जिन धातुओं को हमने आत्मनेपद के प्रकरण में न पढ़ा हो या तो किसी भी निमित्त से वो आत्मनेपद को प्राप्त नहीं करते हो, उन सभी धातुओं को हम यहाँ पर शेष कहते हैं। शेष उन धातुओं से जो शेषभूत है, तेभ्यः शेषभूतेभ्यः धातुभ्यः कर्तरिकारके कर्तरिकारके एक्टिव वॉइस कर्तरिकारके किं भवति, परस्मैपदं भवति इति सूत्रम्। शेषात् कर्तरि परस्मैपदम्। शेषात् नाम आत्मनेपद प्रत्ययस्य निमित्तेन रहितात्। आत्मनेपदस्य यद्यद् निमित्तम् अस्ति तस्मात् निमित्तात् बहिर्भूतं यदस्ति धातु, बहिर्भूतो धातुः आत्मनेपद प्रत्ययस्य निमित्तेन रहितात् तादृशात् धातोः कर्तृकारके कर्तृर्थे परस्मैपद प्रत्ययाः भवन्ति। परस्मैपदं नाम तिप्तस् झि तिप्तस्थ मिब् वस्मस् इति नव परस्मैपदसंज्ञकाः। तथैव शत्रुप्रत्ययोऽपि परस्मैपदसंज्ञकः अस्ति। एते प्रत्ययाः शेषभूताः भवन्ति, शेषभूतेभ्यः धातुभ्यः भवन्ति। इदानीम् आत्मनेपदस्य निमित्तं किं दृष्टं, कदा आत्मनेपदं भवति, अनुदात्तङित आत्मनेपदम् इति दृष्टम्। यदि धातुः अनुदात्तेत् अस्ति तथैव अथवा ङित् यदि अस्ति तदा तस्मात् धातोः आत्मनेपदं भवति। यदि कश्चित् धातुः अनुदात्तेत् नास्ति ङित् अपि नास्ति तर्हि तस्मात् शेषभूतात् कर्तरि परस्मैपदं भवति। उदाहरणं पश्यन्तु। भू इति धातुः, भूसत्तायाम् आदिमः धातुः। तत्र भू इत्यत्र कोऽपि अनुबन्धः नास्ति। अनुबन्धः एव नास्ति इति चेत् तर्हि किं स्यात्, अनुबन्धः नास्ति
अतः आत्मनेपदस्य निमित्तमेव नास्ति। आत्मनेपदस्य निमित्तं नास्ति इति चेत् तर्हि किं स्यात्? शेषात् कर्तरि परस्मैपदम्। अतः भूधातोः कर्तरिकारके भवति भवतः भवन्ति इति भवति, परस्मैपदमेव भवति। एवमेव अग्रे गघः सने इति धातुः। गघः सने इति धातुर्वर्तते। तत्र गघ इत्यत्र योऽयं घकारः द्वितीयः, सः अनुनासिकः अस्ति, सानुनासिकः, स च उदात्तः अस्ति। अयं घकारोत्तरः सानुनासिकः अकारः उदात्तगुणयुक्तः अस्ति, अनुदात्तः नास्ति, उदात्तः अस्ति। उदात्तः इत्यस्ति, अतः उदात्तेत्। अयं गघ इति धातुः उदात्तेत्। उदात्तेत् धातोः किं स्यात्? अनुदात्तेत् धातोः आत्मनेपदम्। उदात्तेत् तर्हि उदात्तेत् इत्यस्मात् धातोः परस्मैपदं भवति इति नियमः। अतः गघति, घघति इति रूपम्। एवमेव मथे विलोडनम् इति, मथे विलोडने इति सूत्रम् इति धातुः। मथे इति एकारः इत्संज्ञकः अस्ति। एकारः सानुनासिकः इत्संज्ञां लभते। अयम् एकारः कीदृशः अस्ति? उदात्तः अस्ति, उदात्तगुणयुक्तः अस्ति, अनुदात्तः नास्ति। अनुदात्तः नास्ति चेत् अनुदात्तेत् न, तर्हि मथे इति उदात्तेत्। उदात्तः इति यस्य सः उदात्तेत्। उदात्तेत् धातुः अस्ति इति चेत् तर्हि अस्मात् किं भवति? मथति इति परस्मैपदमेव भवति, आत्मनेपदं न भवति। अनुदात्तेत् यदि स्यात् तर्हि आत्मनेपदं स्यात्, परन्तु अनुदात्तेत् नास्ति, उदात्तेत्। अतः परस्मैपदं। भ्रमु, भ्रमुचलनम् इति अस्ति। इदानीं भ्रमु इति उकारः अस्ति, मकारोत्तरः उकारः, सः कीदृशः अस्ति इति चेत् अनुनासिकः अस्ति। अतः इत्संज्ञां लभते, उपदेशे जनुनासिक इत्। इदानीम् इत्संज्ञायां सत्यां तस्य किं भवति? उदित् भवति। उदित् एव न, अपि च सः उदात्तेत् अपि, उदात्तः अस्ति सः, अतः उदात्तेत्। उदात्तेत् अस्ति, अतः किं भवति? भ्रमति इति परस्मैपदमेव भवति, आत्मनेपदं न। आत्मनेपदस्य यत् निमित्तं तद् निमित्तं यदि नास्ति तर्हि तत्र परस्मैपदं स्यात्। यदि वाक्यं पश्यामश्चेत् अटादजः उदात्ताः उदात्तेतः इति अस्ति चेत्, अटादजः उदात्ताः उदात्तेतः, तत्र उदात्तेतः परस्मैभाषाः इति वदन्ति। परस्मैभाषाः इति तत् परिणामकथनं। वस्तुतः उदात्तेतः इति लक्षणम्, उदात्तेतः इति चेत् तर्हि ते परस्मैपदिनः इत्यर्थः। यथा एधादजः कथ्यन्ताः षट्त्रिंशत् उदात्ताः अनुदात्तेतः। अनुदात्तेतः इति श्रवणेन किं ज्ञातम्? अनुदात्तेत् अस्ति चेत् तर्हि अनुदात्तङ्गित आत्मनेपदम् इति आत्मनेपदम्। यदि उदात्तेत्, उदात्तेतः, अनुदात्ताः उदात्तेतः, उदात्ताः उदात्तेतः इति अस्ति चेत् तर्हि उदात्तेत् इत्युक्ते परस्मैपदम्। अवगतं वा? एते परस्मैपदिनः, शेषात् कर्तरि परस्मैपदम्। इदानीं केचन धातवः परस्मैपदमपि लभन्ते, आत्मनेपदमपि लभन्ते, इत्युक्ते तस्य पदद्वयम्, उभयपदम् अस्ति। ते कीदृशाः धातवः इति जिज्ञासायां स्वरितञ्तः कर्तृभिप्राये क्रियाफले इति एकं सूत्रमस्ति। ये धातवः स्वरितेतः सन्ति तथैव इत् चवर्गपञ्चमः चका च छ ज झ ञ ञकारः इति अस्ति, स्वरितेत् अथवा इत् सन्ति चेत् तर्हि तेभ्यः आत्मनेपदं भवति। कदा? कर्तृभिप्राये क्रियाफले। कर्तृभिप्राये क्रियाफले इत्युक्ते किं पश्यामः। येषां स्वरितः ञकारो वा इत्संज्ञकः भवति तर्हि तेभ्यः धातुभ्यः क्रियाफलम् आत्मगामि चेत् आत्मनेपदं, परगामि चेत् परस्मैपदम् इति।
इदानीं क्रियां काचित् करोति, पठति, लिखति, पचति इति एवं क्रियां करोति। क्रिया क्रियायाः फलमपि भवति। गमनस्य किं फलम्? उत्तरदेशप्रापणं फलम्। ग्रामं गच्छति इति चेत् ग्रामं क्रियया आप्नोति, हि रीचस्। गमनस्य गमनस्य फलं किं? गमनक्रियायाः फलं किम् इति चेत् उत्तरदेशप्रापणं, टु अटैन् दि डेस्टिनी, डेस्टिनेशन् अथवा तदेव उत्तरदेशस्य प्रापणं गमनक्रियायाः फलम्। एवं वा? विक्लेदनं पाकक्रियायाः फलम्। एवं फलं क्रिया अस्ति चेत् तर्हि क्रियया किमपि फलम् अपेक्षितं भवति। तदेव कृष्णः भगवद्गीतायां वदति, सः कर्म कुरु, फलस्य अपेक्षां मा कुरु इति। एवं वा? कर्मणि एव अधिकारः ते, मा फलेषु इति वदति खलु कृष्णः। इत्युक्ते यत्र यत्र कर्म, यत्र यत्र क्रिया भवति तत्र क्रियायाः अनन्तरं फलं भवति। इदानीं तत् फलं, क्रियायाः फलं यदस्ति तत् यदि आत्मगामी स्वगामी अस्ति चेत् तर्हि तत्र आत्मनेपदम्। यदि क्रियायाः फलम् अन्यस्मै करोति चेत्, इदं फलम् अन्यस्मै भवतु इति करोति चेत् तर्हि तत्र परस्मैपदम्। आत्मनेपदम्, फलं विच इज डायरेक्टेड टू मी, myself, फलम विच इज डायरेक्टेड टू अदर्स, परस्मैपदम। अपने लिए करे तो आत्मनेपदम, दूसरों के लिए करे, जो फल, जो क्रिया का फल जो दूसरों के मिलने के लिए अगर करे तो उसको परस्मैपद कहते। सभी धातुओं का ऐसा है क्या? नहीं। न सर्वेभ्यः धातुभ्यः इदम्, केवलं ये धातवः स्वरितेतः, स्वरितः इत्संज्ञकः यस्य अस्ति ते धातवः, तथैव इत् चवर्गपञ्चमः, चवर्गपञ्चमः यदि नकारः इत् अस्ति चेत् तेभ्यः एव इयं परीक्षा। यत् अथवा यो धातुः स्वरितेत् अथवा इत् तत् तत्स्था अथवा तद्गतं यत् फलं, तेन धातुना या क्रिया अभिव्यज्यते, तस्याः क्रियायाः यत् फलमस्ति तत् फलं यदि आत्मगामी तर्हि आत्मनेपदं, परगामी चेत् परस्मैपदम् इति नियमः। उदाहरणं पश्यामश्चेत् स्पष्टं भवति। यजते, यजति इति, यागं करोति, देवपूजां करोति इति अस्ति। यजति, यज इति धातुः अस्ति, तत्र यज धातोः योऽयम् अकारः अस्ति, अयम् अकारः सः स्वरितः अस्ति, तस्य इत्संज्ञा भवति, यज् इति अवशिष्यते। अकारः स्वरितः इति स्वरितेत्। इदानीं यज् इति धातोः देवपूजां यदि स्वस्मै करोति तर्हि आत्मनेपदम्, अन्यस्मै करोति तर्हि परस्मैपदम्। उदाहरणार्थं गृहे उपविश्य यदि देवपूजां करोति तर्हि स्वस्मै करोति। एवं वा? यदि कश्चित् पुरोहितः बहिर्देशात् आगच्छति, आगत्य पूजां निर्वर्तयति, सः पुरोहितः कस्मै करोति? अन्यस्मै, यजमानाय करोति। अयं ऋत्विक् अन्यस्मै करोति, अन्यस्मै यजमानाय करोति। तर्हि ऋत्विक् यद् ऋत्विक् यजनक्रियां करोति चेत् तर्हि तत् अन्यस्मै अस्ति, अतः तत्र यजति ऋत्विक्। यजते यजमानः, यजमानः आत्मनः इदं फलं स्यात् इति कृत्वा यजते। अयं ऋत्विक् यजमानाय इदं फलं स्यात् इति यजति इति भवति। यजते, यजति, एवमस्ति। अत्र कथं ज्ञायते? अस्मात् धातोः आत्मनेपदम्, अस्मात् धातोः परस्मैपदमपि इति चेत् स्वरितेत्, यदि धातुः स्वरितेत् अस्ति तर्हि आत्मनेपदं परस्मैपदं च। तत्र नियमः अयमपि अस्ति, आत्मगामी परगामी, क्रियायाः फलं क्रियाफले कर्तृभिप्राजे इति। तथैव डुपचष् पाके इति धातुः, डुपचष् इति अस्ति। डुपचष् इत्यत्र डु इति इत्संज्ञा,
चकारोत्तरः सानुनासिकः अकारः सोऽपि इत्संज्ञकः। शकारः हलन्त्यम् इति सूत्रेण इत्संज्ञा लभते। एवञ्च पच् इति अवशिष्यते। पच् इति धातुः कीदृशः अस्ति इति चेत् स्वरितेतः, स्वरितेत् अस्ति। अयं चकारोत्तर अकारः सानुनासिकः, सः केवलम् अनुनासिकः न, स्वरितः अपि अस्ति। सः स्वरितः इत्संज्ञकः यस्य, सः स्वरितेत्। एवं च अस्मात् स्वरितेत् धातोः किं भवति, आत्मनेपदं परस्मैपदम् इति उभयं भवति। यदि पाकक्रियां विक्लेदनरूपां क्रियाम् अथवा क्रियायाः फलं विक्लेदनं यदस्ति तत् फलम् आत्मगामी यदि अस्ति चेत् तर्हि पचते, आत्मनः कृते पचते। परस्मै अन्येभ्यः करोति चेत् पाकक्रियां तर्हि तत्र पचति। पाचकः पाचकः पचति। बालः स्वस्मै अथवा ब्रह्मचारी, ब्रह्मचारी कृते पाकः नास्ति, स्वयं पचते। स्वस्मै पचते, स्वस्मै इति पदस्य अपेक्षा नास्ति, पचते इत्युक्ते स्वस्मै करोति इत्यर्थः। पचते पचति इति एवमेव डुदाय् दानं करोति इति। अत्र डुदाय् इत्यत्र डु अनुनासिकः अनुबन्धः गच्छति। यकारः चवर्गपञ्चमः दाय् इति यकारः सः इत्संज्ञको भवति हलन्त्यम् इति सूत्रेण। अतः डुदाय् धातुः इदानीं दा धातुः इयित् अस्ति। इयित् अस्ति चेत् तर्हि तस्मात् उभयपदं परस्मैपदम् आत्मनेपदं च। अतः ददाति दत्ते इति एतदुभयं भवति। यदि स्वस्मै ददाति, स्वलाभाय करोति चेत् दानक्रियां करोति तर्हि ददाति, अन्यस्मै लाभाय करोति तर्हि तत्र दत्ते। एवमेव डुक्रिङ् इति धातुः, डुक्रिङ्, डुक्रिङ् करणे। इदानीं डुक्रिङ् इत्यत्र चवर्गपञ्चमः यकारः इत्संज्ञकः अस्ति, इत्। अतः कृ धातुः इत् अस्ति। इत् अस्ति अतः कारणम् अतः किं भवति, उभयपदं भवति, करोति कुरुते, एतदुभयं सिद्ध्यति। अवगतं वा? एवं च यत्र यत्र स्वरितेतः इति भवति, पचादजः स्वरितेतः, अनुदात्ताः स्वरितेतः इति अस्ति वाक्यं। पचादजः अनुदात्ताः स्वरितेतः इति अस्ति चेत् तर्हि स्वरितेतः इत्यस्य को अर्थः, उभयपदिनः इत्यर्थः। एते धातवः परस्मैपदम् आत्मनेपदं च लभन्ते इत्यर्थः। अवगतं वा? एवं च गणज्ञानम् अनुबन्धज्ञानम् एतदुभयमस्ति चेत् तर्हि यू कवर्ड ऑल 10 लकारास्। पश्यामः। धातोः गणे ज्ञाते, अयं धातुः कस्मिन् गणे अस्ति इति ज्ञातमस्ति। तर्हि किं किं तेन ज्ञातं भवति इति चेत् लट् लोट् लङ् विधिलिङ् इति एषु सार्वधातुकलकारेषु कः विकरणप्रत्ययः इति ज्ञातः भवति। एवं वा? कन्क्लूडिङ्ग् स्लैड् इदम्। इत्युक्ते गणे ज्ञाते सति, धातोः गणे ज्ञाते सति सार्वधातुकलकारेषु लट् लोट् लङ् विधिलिङ् इति एषु लकारेषु विकरणप्रत्ययः कः इति ज्ञातः भवति। तथैव धातोः इत्संज्ञायां ज्ञातायां एकैकस्यापि धातोः कः इत्संज्ञकः वर्णः, उदात्तो वा स्वरितो वा ङित् वा ङित् वा कवर्गपञ्चमः ङित् वा चवर्गपञ्चमः ङित् वा उदात्तः वा अनुदात्तो वा कः इत्संज्ञकः अत्र इति अनुबन्धः सम्यक् ज्ञातः अस्ति चेत्, इत्संज्ञा सम्यक् ज्ञाता चेत् तर्हि सर्वेषु लकारेषु कर्तरि सर्वेषु लकारेषु आत्मनेपदं वा परस्मैपदं वा उभयपदं वा इति पदं सुज्ञातं भवति। इदानीं धातुपाठं यदि उद्घाटयन्ति तत्र धातुं पश्यन्तु। धातोः अधस्तात् एकं वाक्यं भवति, तत्र इदं लिखितं भवति,
एते धातवः अस्मिन् लघुगणे पठिताः एते धातवः अनुदात्ताः उदात्तेतः इति भवति। अनुदात्ताः उदात्तेतः, उदात्तेतः नाम किम्? आत्मनेपदं न उभयपदमपि न, केवलं परस्मैपदम् इत्युक्ते एते धातवः परस्मैपदिनः। कस्मिन् गणे अस्ति इति पश्यन्तु। यदि स गणः भ्वादिः अस्ति चेत् तर्हि शब्विकरणः परस्मैपदिनः, शब्विकरणाः परस्मैपदिनः। यदि अदादिगणे पठितम् इदं वाक्यमस्ति चेत् तर्हि अदादिगणे पठिताः एते धातवः शब् लुक् विकरणाः, शब्लुक् शब्विकरणं परन्तु तस्य लुक् भवति, अतः शब्लुक् विकरणाः परस्मैपदिनः। इति इदमेव वाक्यम् उदात्ताः उदात्तेतः इति वाक्यं तत्र क्रियादिगणे पठितमस्ति चेत् तर्हि ऊ विकरणाः क्रियादिभ्यः श्ना खलु, क्षम्यतां, श्ना श्ना विकरणाः उदात्ताः परस्मैपदिनः इत्यर्थः। लट् लोट् लङ् विधिलिङ् लकारेषु एतत् तथैव अनुबन्धस्य ज्ञाने सति पदमपि ज्ञातं भवति। अवगतं वा? इदानीं सारधातुकलकाराः सम्यक् ज्ञाताः। इदानीं तथैव आत्मनेपदं परस्मैपदम् उभयपदं कुत्र कुत्र भवति इत्यपि ज्ञातम्। इदानीम् अन्ये केचन आर्धधातुकलकाराः इति प्रसिद्धाः सन्ति खलु, अन्यविकरणाः स्य सा सिच् सरि स्य सिच् तास् इत्यादयः। एतेषां का गतिः? आर्धधातुकलकारेषु विकरणप्रत्ययाः सिच् तास् स्य इति एते प्रत्ययाः निर्णिताः एव सन्ति। निर्णिताः नाम किम्? तेषां ज्ञानं पूर्वमेव अस्ति इत्यर्थः। लुङ्लकारे सिच् प्रत्ययो भवति, लुट् लकारे तास् प्रत्ययो भवति, सर्वेभ्यः धातुभ्यः। एवं वा? तथैव लृट् लकारे भविष्यत् काले लृट् लकारे स्या प्रत्ययो भवति, भविष्यति, करिष्यति, पक्ष्यति इति तत्र स्या प्रत्ययः भवति इति ज्ञातमेव। इदानीं तत्र आर्धधातुकलकारेषु विकरणाः ज्ञाताः, आर्धधातुकलकारेषु आत्मनेपदं परस्मैपदम् उभयपदमपि ज्ञातं। तत् आत्मनेपदम् आर्धधातुकलकारम् इत्येव न, अपि तु सर्वत्र लकारेषु किं पदं भवति? यदि धातुः उदात्तेत् अस्ति तर्हि परस्मैपदम्, अनुदात्तेत् अस्ति चेत् आत्मनेपदं, स्वरितेत् अस्ति चेत् अथवा ईत् अस्ति चेत् तर्हि उभयपदम् इति सर्वं ज्ञातं। सर्वत्र दशसु लकारेषु एवं नियमः अस्ति। विकरणप्रत्ययाः सार्वधातुकानां तावत्, सार्वधातुकलकाराणां तावत् गणेन ज्ञातम्, आर्धधातुकलकाराणाम् एतेषां तावत् सूत्रात् ज्ञातम्। इत्युक्ते सर्वं कवर्ड् अस्ति वा इति चेत् किञ्चित् अवशिष्टमस्ति। किम् इति चेत् पश्यन्तु। इदानीं पक्ता इति प्रयोगः। पक्ता, पक्तारौ, पक्तारः, पक्तासि, पक्तास्थः, पक्तास्थ, पक्तास्मि, पक्तास्वः, पक्तास्मः इति लुट् लकारस्य अयं प्रयोगः। पच धातोः लुट् लकारः। अत्र पक् पच् चकारस्य ककारादेशः कुत्वं पक्ता इति रूपं जातं। भवतु अत्र इकारस्य श्रवणं नास्ति, इकारः न श्रूयते, परन्तु तथैव लुट्लकारे एव क्वचित् एधिता इति रूपम्, एधधातोः लुट्लकारे एधिता, एधितारो, एधितारः, एधितासे, एधितासाथे, एधिताद्वे, एधिताहे, एधितास्वहे, एधितास्महे इति एवं रूपाणि चलन्ति। एधिता इति रूपम्, एत्ता इति रूपं नास्ति, सारी क्षम्यताम्, एद्धा, एद्धा इति रूपं न जायते। अत्र इकारः श्रूयते, स एव लुट्लकारः क्वचित् इकारेण सह प्रयुज्यते, स एव लुट्लकारः ता, परन्तु तत्र क्वचित् इकारः अस्ति क्वचित् नास्ति। इदं कथं? लुट्लकारे तास् प्रत्ययः निर्णीतः, क्वचित् तास् धातोः तास् प्रत्ययोर्मध्ये इकारः श्रूयते, क्वचित् धातु प्रत्ययोर्मध्ये इकारः न श्रूयते। अयमेकः सन्देहः। किं लुट्लकारे एव वा इति चेत् तथा न, अन्यत्रापि।
लुङ् लकारेपि सिच् प्रत्ययः अचैषीत्। हाँ, अचैषीत् इति प्रयोगः। अत्र चै षकारयोर्मध्ये, चै शी इत्यनयोर्मध्ये इकारस्य श्रवणं नास्ति। ईकारस्य श्रवणं स भिन्नः, ईकारः भिन्नः। हाँ, ईकारः भिन्नः, इकारः अयम्। इकारः न श्रूयते, परन्तु अलावीत् इत्यत्र इकार ईकारयोः अलावीत् अलाविष्टाम् अत्र मया क्षम्यताम्, अलाविष्टाम् इति प्रयोगः द्रष्टव्यः, दर्शनीयः चेत् अलाविष्टाम् अथवा अलावीत् इत्यत्र अपि इकारः श्रूयते। इकारः अस्ति, अचैषीत् इत्यत्र इकारः नास्ति। लुङ्लकारे अपि क्वचित् इकारः श्रूयते, क्वचित् न। एवमेव लुट् लकारे, अल लृट् लृट् लकारे भविष्यत्काले तोष्यति, स्तोष्यति, ष्टुनिस्थितो स्तोष्यति इत्युक्ते तत्र स्तुतिं करोति, स्तुतिं करिष्यति, स्तोष्यति सः स्तुतिं करिष्यति इति। तत्र स्तोष्यति इत्यत्र इकारः नास्ति, भविष्यति इत्यत्र इकारः अस्ति। कथमिदं? लुट् लकारे, लुङ् लकारे, लृट् लकारे अथवा लृङ् लकारे च इकारः क्वचित् अस्ति, क्वचित् नास्ति। कथमिदं ज्ञायते? यदि धातुपाठे अस्य ये धातवः, एते धातवः ये सन्ति ते इकारं लभन्ते, ते अन्ये इकारं न लभन्ते इति कृते तत्र काचित् व्यवस्था कल्पिता अस्ति वा इति जिज्ञासायां सूत्रकारः अथवा सूत्रकारः धातुमध्ये एव करोति व्यवस्था। इडागमः इति कश्चित्, इडागमः इति कश्चित् काचित् व्यवस्था अस्ति। इडागमः, कोऽयम् इडागमो नाम सार्वधातुकप्रत्ययाः आर्धधातुकप्रत्ययाः इति धातोः विहिताः द्विविधाः प्रत्ययाः। एवं वा? धातोः विहिताः, दोस् प्रत्ययास् which are derived from the dhatus. Among them some are सार्वधातुकाः, the rest is आर्धधातुकाः। तो यदा सार्वधातुकाः केचित् आर्धधातुकाः केचित् इति अस्माभिः सम्यक् ज्ञातं। तेषु ये आर्धधातुकसंज्ञकाः प्रत्ययाः सन्ति, आर्धधातुकप्रत्ययाः सन्ति, तेषां विषये अयं नियमः। अत्र आर्धधातुकस्य इड् बलादेः इति एकं सूत्रमस्ति। ये प्रत्ययाः आर्धधातुकसंज्ञकाः सन्ति तेषां स्वरूपम् एकवारं पश्यन्तु, अवलोकयन्तु। प्रसङ्गेषु किम् अयम् आर्धधातुकप्रत्ययः वलादिः स्यात्। वलादिर्नाम किं? हकार यकारं वर्जयित्वा अन्यत् सर्वं व्यञ्जनं वल् इति मध्ये आगच्छति। वल् प्रत्याहारे हकारं यकारं च वर्जयित्वा, हकारं यकारं च वर्जयित्वा व्यञ्जनादिः स्यात्। क ख ग घ ङ च छ ज झ वर्गपञ्चमाः पञ्चकः। तदनन्तरम् अवर्गीयव्यञ्जनानि, वर्गीयव्यञ्जनानि, अवर्गीयव्यञ्जनानि सर्वं। परन्तु अवर्गीयव्यञ्जनेषु हकारः एवं यकारः एतौ वर्जयित्वा यद्यद् व्यञ्जनादि सन्ति, व्यञ्जनादि अस्ति, व्यञ्जनादिः प्रत्ययः आर्धधातुकसंज्ञकः, तस्य इडागमः भवति। इडागमः नाम किम् इति चेत् आद्यन्तोटकितौ इति अस्ति। इट् इति आगमः। इट् इति आर्धधातुकस्य इट् भवति। आर्धधातुकस्य इट् इत्युक्ते आर्धधातुकस्य स्थाने इति। परन्तु तत्र आर्धधातुकस्य स्थाने न, अपि तु आर्धधातुकस्य आदौ इत्यर्थः। आद्यन्तोटकितौ इति सूत्रम्। यदि षष्ठी निर्दिष्टस्य कश्चित् प्रत्ययस्य टित् आगमः एवं कित् आगमः भवति चेत् तर्हि सः आदौ टित् भवति, अन्ते कित् भवति इति नियमः। आद्यन्तोटकितौ इति। अत्र टितं पश्यामः। स च सूत्रेण आद्यन्तोटकितौ इति सूत्रेण प्रत्ययस्य आद्यवयवः भवति। अर्थात् यस्य प्रत्ययस्य इडागमः विहितः सः तस्मात् प्रत्ययात् पूर्वं भवति। उदाहरणं पश्यन्तु, इडागमस्य उदाहरणम्। इदानीं तव्यत् इति प्रत्ययः। अयं तव्यत् आर्धधातुकसंज्ञकः। पठ् इति धातुः। पठ् इति धातोः तव्यत् प्रत्ययः कृतः।
आर्धातुकसंज्ञकः अस्ति। आर्धातुकः कीदृशम् अयम् आर्धातुकम् इति चेत् वलादिः इत्युक्ते यकार हकारं वर्जयित्वा व्यञ्जनादि, एवं वा? अयं त वर्गीयेषु आगच्छति तकारः। अतः अयं वलादिरस्ति। वल् वर्णः आदौ यस्य तादृशः अयम् आर्धातुकप्रत्ययः। तस्य आर्धातुकस्य इट् इति भवति आगमः, इडागमः। सः कस्मात् पूर्वं भवति? तव्य इति प्रत्ययस्य आदौ भवति। तस्मात् प्रत्ययात् पूर्वं भवति। पठ ईतव्यं, पठितव्यम् इति रूपं भवति। एवमेव भूधातोः अनन्तरं स्य इति प्रत्ययः आगतः। स्य इति आर्धातुकसंज्ञकः स्य प्रत्ययः। अयं सकारः वलादिरस्ति, आर्धातुकसंज्ञकः अपि अस्ति। अतः तस्य किं भवति? इट् इति आगमः भवति। अयम् इडागमः कुत्र भवति? स्य इत्यस्य पूर्वं भवति। भूयिष्य, भविष्य, भविष्यति इति रूपम्। एवमेव चलिष्यति, अत्र स्य प्रत्ययः आर्धातुकसंज्ञकः वलादिः, तस्य इडागमः भवति। अत्र आर्धातुकस्येट् वलादेः इति सूत्रे किं द्रष्टव्यम् इति चेत् आर्धधातुकप्रत्ययः स्यात्। इत्युक्ते आर्धधातुकमस्ति इति चेत् कश्चित् धातुरस्ति इत्यर्थः। अवगतं वा? धातोरेव विहितस्य प्रत्ययस्य आर्धातुकसंज्ञा। यदि आर्धधातुकस्य कार्यं भवति इति चेत् तत्र धातुः अस्ति इति अवगम्यते। धातोः विहितं यत् आर्धधातुकं तच्चेदार्धधातुकं वलादिः, तर्हि तस्य आर्धधातुकस्य, वलादेः आर्धधातुकस्य इडागमो भवति। अत्र धातुविषयकः नियमः नास्ति, केवलम् आर्धधातुकम् आर्धधातुकस्य वलादेरार्धधातुकस्य इडागमो भवति। अयं प्रत्ययः वलादिः स्यात्, आर्धधातुकसंज्ञकः प्रत्ययः वलादिः स्यात्, हकारादिः अथवा यकारादिः न स्यात्। तादृशम् आर्धधातुकं यदि अस्ति तर्हि तस्य इडागमो भवति। इदानीम् अयम् इडागमः सर्वेभ्यः धातुभ्यः अनन्तरं विद्यमानस्य वलादेरार्धधातुकस्य इडागमो भवति इति सूचयति। आर्धधातुकस्य इड् वलादेः धातोः विषये कोऽपि नियमः नास्ति, एवं वा? इत्युक्ते सर्वत्र प्रसक्तम् इडागमकार्यं, सर्वत्र प्रसक्तं, सर्वत्र गच्छति इडागमः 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 इति। सर्वत्र वलादेरार्धधातुकं दृष्ट्वा इट्, वलादेरार्धधातुकः इट्, वलादेरार्धसंज्ञकः इट् भवति भवति इति सर्वत्र इडागमः प्रसक्तः। इदानीम् अतिप्रसक्तं वारणीयम्। अतिप्रसक्तम् इटं वारयितुं सूत्रकारः किं करोति? अबाध इत्यत्र सिच्, सिच् इति लुङ्लकारस्य अबाधिष्ट इति रूपं। बाध इ सिच् इत्यस्य सकारस्य इडागमः भवति, अबाधिष्ट इति रूपं भवतु। इदानीम् इडागमः सर्वत्र प्रसक्तः। तं अतिप्रसक्तम् इटं वारयितुं, सर्वत्र वारयितुं किं करोति सूत्रकारः इति पश्यन्तु। आर्धातुकस्य प्रत्ययस्य इडागमः भवति इति चेत् सर्वधातुभ्यः स्यात्, सर्वधातुभ्यः किं स्यात्? इडागमः स्यात्। तथा च सति अतिप्रसङ्गः भवति। सर्वेभ्यः धातुभ्यः विहितस्य आर्धातुकप्रत्ययस्य वलादि आर्धातुकस्य इडागमो भवति इति चेत् सर्वत्र गच्छति इडागमः। अमुं दोषं वारयितुं सूत्रकारः किं करोति? एका च उपदेशे अनुदात्तात् इति सूत्रं करोति। एका च उपदेशे अनुदात्तात्। इदानीं धातुपाठस्य विषयः आगतः। एकाचः उपदेशे यः एकाच, उपदेशे नाम धातुपाठे यः एकाच, अनुबंधे लोपे कृते यः एकाच। उदाहरणार्थं पच्, उपदेशे एकाच, अनुबंधलोपे कृते पच् इति अवशिष्यते। अयं पच् एकाच अस्ति। एकाच धातुः अपरः अनुदात्तः च। उपदेशे एकाचः अनुदात्तात्, एकाचः इति पंचमी, कीदृशात् अनुदात्तात्? एकाचः अनुदात्तात्। एकः अच यस्य, यस्य धातोः एक एव अच भवति, तादृशात् अनुदात्तात् धातोः, धातोः गुणः एव अत्र वर्ण्यते।
अनुबंधस्य अनुबंधे कः गुणः आसीत्? अनुदात्ते तस्ति वा उदात्ते तस्ति वा स्वरिते तस्ति वा? न, उदात्तः अस्ति वा अनुदात्तः अस्ति वा स्वरितः अस्ति वा इति द्रष्टव्यम्। ये धातवः उपदेशे एव धातुपाठे एव अनुदात्ताः पठिताः सन्ति, तेभ्यः धातुभ्यः अनन्तरं विद्यमानस्य आर्धातुकसंज्ञकप्रत्ययस्य इडागमः न भवति इति वदति। नेडवशिकृति इति सूत्रम्। तस्मात् न इट् इति अनुवर्तते। उपदेशे एकाचः अनुदात्तात् इट् न इति नियमः। इदानीं धातुः उदात्तः अस्ति चेत् इडागमः भवति। यस्य इडागमः भवति सः धातुः सेट् इति व्यवह्रियते। यस्मात् धातोः परस्य प्रत्ययस्य इडागमप्राप्ति सामर्थ्यं वर्तते स धातुः सेट् इति कथ्यते। इटा सह वर्तते सेट्। धातुः अनुदात्तः अस्ति एकाचोपदेशे अनुदात्तात्। यदि धातुः अनुदात्तः पठ्यते तर्हि विद्यमानः इट् नास्ति, सः धातुः अनिट् भवति। इत्युक्ते एकाचोपदेशे अनुदात्तात् सूत्रेण आर्धातुकप्रत्ययस्य बलादेर् आर्धातुकप्रत्ययस्य इडागमनिषेधः क्रियते। अतः सः धातुः अनिट् इति व्यवह्रियते। अविद्यमानः इति यस्य सः अनिट्। यस्मात् धातोः परस्य आर्धातुकप्रत्ययस्य इडागमप्राप्ति सामर्थ्यं न वर्तते स धातुरेव अनिट् इति कथ्यते। अवगतं वा? एवमेव वेट्। इदानीं लोके केवलम् इट् सहितं रूपम् इड् रहितं रूपम् इति न, क्वचित् धातवः तादृशाः सन्ति इड् रहितमपि दृश्यन्ते इड् रहितमपि दृश्यन्ते। इटा सह दृश्यन्ते अनिटः अपि भवन्ति केचित्। कथमिदम् इत्युक्ते विकल्पः इट् अस्ति। वा इट् वेट्। यस्मात् धातोः वलादेर् आर्धातुकस्य विकल्पेन इडागमः भवति। इडागम प्राप्ति सामर्थ्यं विकल्पेन एकवारं भवति एकवारं न भवति इति स धातुः वा इट् वेट् इति उच्यते। इदानीं धातुपाठं पश्यन्तु। प्रथमः धातुः कथमस्ति? भूसत्तायाम् उदात्तः अस्ति, एवं वा? उदात्तः। उदात्तः नाम किम्? अनुदात्तः नास्ति। एकाच अस्ति वा भूधातुः? एकाच अस्ति। उदात्तः अस्ति वा अनुदात्तः अस्ति वा? वाक्यं किं दत्तम्? उदात्तः इति अस्ति। उदात्तः अस्ति इति चेत् एकाच उपदेशे अनुदात्तात् सूत्रनियमे आगच्छति वा? विल दैट कम इनटू द रेडार ऑफ एकाच उपदेशे अनुदात्तात्? न। तर्हि भूधातोः इडागमो भवति। You add any sort of ardhatuka pratyaya, that ardhatuka pratyaya will have ikara in front of it. Bhavishyati, bhavita, bhavit, bhavitavyam. एवं कृत्वा भूधातुः उदात्तः पठ्यते। अनन्तरं ये धातयः कथ्यन्ताः 36 उदात्ताः अनुदात्तेतः इति अस्ति। उदात्ताः अनुदात्तेतः इति अस्ति। उदात्ताः नाम किम्? उदाहरणार्थम् एध इति धातुर्वर्तते। एध धातोः अनुबन्धलोपे कृते किम् अवशिष्यते? एध् इति। अयम् एध् एकाच अस्ति। उदात्तः अस्ति वा अनुदात्तः अस्ति वा एकारे स्वरः इति चेत् उदात्तः अस्ति। वाक्यं तथैव अस्ति खलु? उदात्ताः अनुदात्तेतः इति। यदि उदात्ताः इति पठितम्, एते धातवः येषां स्वराः सन्ति, ते स्वराः उदात्तगुणयुक्ताः सन्ति। उदात्ताः सन्ति ते तर्हि तस्मात् इडागमो भवति। उदाहरणानि पश्यामः। धातुः उदात्तः इति अस्ति चेत् उदात्तः अनुदात्तेतः, उदात्तः उदात्तेतः, उदात्तः स्वरितेतः, उदात्तः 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 इति यदि पठ्यते तर्हि तेभ्यः धातुभ्यः इडागमः भवति इति नियमः। सेट्। एते धातवः सेट्। उदाहरणं भूधातुः उदात्तः पठ्यते, अतः इडागमः भवति। भू ईता भविता इति रूपं। पठधातुः उदात्तः पठ्यते,
अतः पकारोत्तरः अकारः उदात्तः, अतः तस्मात् विहितस्य आर्धातुकप्रत्ययस्य इडागमो भवति, पठिता इति रूपं जायते। एवमेव श्लाघ्रकथने इति धातुः, श्लाघ इति अवशिष्यते। एका च धातुः अस्ति, परम् अत्र आकारः उदात्तः अस्ति। घ इत्यत्र अनुनासिकः सः अनुदात्तः, अनुदात्तेत् तस्य किम् अन्यत् प्रयोजनं, धातोः यः स्वरः अस्ति, यः स्वरः न लुप्यते, अनुबन्धलोपेन अनुबन्धकृतलोपेन न गच्छति, यः तिष्ठति स्वरः, स स्वरः कीदृशः अस्ति इति चेत् अत्र उदात्तः अस्ति। अतः तस्य श्लाघ इति धातोरनन्तरं विहितस्य आर्धातुकप्रत्ययस्य इडागमः भवति। श्लाघिता, श्लाघितारो, श्लाघितारः, श्लाघिष्यति, क्षम्यतां, श्लाघ आत्मनेपदं, श्लाघिष्यते इति रूपम्। एवम् इदानीं केचन धातवः अनुदात्ताः पठिताः, अनुदात्ताः उदात्तेतः, अनुदात्ताः अनुदात्तेतः, अनुदात्ताः स्वरितेतः इति अनुदात्ताः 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 इति पठिताः वाक्यम्। यदि अनुदात्तः इति पठितः अस्ति चेत् अत्र वाक्ये इदं पदम् अनुदात्तः इति चेत् तर्हि ते धातवः इडागमं न लभन्ते, अथवा तेभ्यः धातुभ्यः विहितस्य आर्धातुकप्रत्ययस्य इडागमः न भवति इत्यर्थः। उदाहरणार्थं डुपचष्पाके इति। इदानीं डुपचष् इत्यत्र चकारः, चकारोत्तर अकारः स्वरितः, स्वरितेत्, डु इत्, ष इत् सर्वमस्ति, परन्तु धातोः मध्ये स्वरः कः इति चेत् अनुदात्तः। अयं धातुरनुदात्तः अस्ति। पच् इत्यत्र पच् इति भवति। पच् इति धातुः पकारः अनुदात्तः अस्ति, अतः अनुदात्तः अस्ति, एकाच् अस्ति, अतः अस्मात् धातोरनन्तरम् इडागमः न भवति आर्धातुकस्य। पक्, पच्ता, पक्ता इति रूपम्। एवमेव डुदाय् इति धातुः, डुदाय् इत्यत्र ङित् अस्ति, डु इत् अस्ति, अयं धातुः एकाच् अस्ति वा, एक एव अच्, दा इत्यत्र आकारः एकाच् अस्ति, अपि च अनुदात्तः अपि अस्ति। दा धातुः अनुदात्तः पठितः, अतः तस्मात् विहितस्य आर्धातुकप्रत्ययस्य किं न भवति, इडागमः न भवति। दाता, दाता दातारो दातारः, दास्यति, एवं तत्र रूपाणि। एवमेव यदि धातुः ऊकारः इत्संज्ञकः अस्ति, तत्र सूत्रमेकम् इदं, स्वरति सूति सूयति धूयि ऊदितो वा इति सूत्रम्। एते धातवः एव, स्वर इति धातुः, सु धातुः, तथैव सु धातुः, धुय् धातुः, स्वरति सूति सूयति। अदादिगणे शु इति धातुः, दिवादिभ्यश्चन्, दिवादिगणे अयम् अपरः सु धातुः। एवं च स्वरति सूति सूयति धूय्, एतेभ्यः तथैव ऊदित धातुः, ऊकारः इत्संज्ञकः यस्य अस्ति, ते ऊदितः। ऊदित धातोरनन्तरं वलादेरार्धातुकस्य प्रत्ययस्य विकल्पेन इडागमो भवति इति सूत्रम्। स्वरति सूति सूयति धूय् ऊदितो वा इति। इदानीं गाहू इति धातुः, गाहू इत्यत्र ऊकारः इत्संज्ञकः अस्ति। इदानीं गाः इति अनुबन्धलोपे इत्संज्ञायां सत्यां तस्य लोपे च कृते ऊदित् अयं गाः, अयं गाः ऊदित् अस्ति। इदानीम् अस्मादनन्तरम् इडागमः विकल्पेन भवति, एकवारम् इट् भवति, एकवारम् इट् न भवति। यस्मिन् पक्षे इडागमः भवति तदा गाहिता इति रूपम्, यस्मिन् पक्षे इडागमः न भवति तत्र गाढा इति रूपम्। एवमेव गुपूरक्षणे इति धातुः, गुपूरक्षणे इति धातोः ऊकारः इत्संज्ञकः अस्ति, गुप् इति अवशिष्यते, ऊदित्। अस्मात् इडागमः एकवारं भवति, इडागमः एकवारं न भवति, ऊदित्वात्, ऊदित् अस्ति इति कारणे। तो यस्मिन् पक्षे इडागमः भवति तदा रूपं किं, गोपिता। यस्मिन् पक्षे इडागमः न भवति तदा गोप्ता। अवगतं वा? इदानीं वाक्यं सम्पूर्णं ज्ञातम्। इदानीं भूधातुः, तस्य अनन्तरम् अर्थः सप्त,
उदात्तः परस्मै भाषः इति अस्ति। उदात्तः इत्युक्ते इडागमसहितः भवति, सेट् अयं धातुः। परस्मै भाषः परस्मैपदी। एवमेव एधाधजः उदात्ताः अनुदात्तेतः। उदात्ताः इत्युक्ते सेटः इडागमसहिताः भवन्ति। अनुदात्तेतः, अनुदात्तेत नाम आत्मनेपदिनः। अनुदात्तः इति संज्ञायस्य स्वरित अनुदात्तङ्गित आत्मनेपदम्। इदानीं धातुपाठस्थानि वाक्यानि पश्यन्तु। एधादजः कथ्यन्ताः उदात्ताः अनुदात्तेतः इति दृष्टम्। इदानीम् एध इत्यादजः कत्थश्लाघायाम् इति तत्पर्यन्तं ये धातवः पठिताः ते कीदृशाः सन्ति? उदात्ताः इत्युक्ते येषां ये अज्वर्णाः सन्ति, एध, स्पर्ध, गाधृ, प्रतिष्ठा, गाधृ, नाथृ इत्यादिषु ये विद्यमानाः स्वराः सन्ति ते स्वराः कीदृशाः सन्ति? उदात्तगुणकाः भवन्ति, गुणकाः सन्ति इत्यर्थः। उदात्ताः सन्ति। तथैव अनुदात्तेतः येषाम् अनुबन्धलोपः भवति, अनुनासिकस्य लोपो भवति, स कीदृशः अस्ति इति चेत् अनुदात्तः अपि अस्ति। अतः अनुदात्तस्य लोपः भवति, उदात्तः तिष्ठति इत्युक्ते कथमस्य अर्थः करणीयः? एधादजः इदं वाक्यं कुत्र अस्ति? भ्वादिगणे अस्ति। इत्युक्ते कथं व्यवहरणीयम्? एधादजः शब्विकरणाः, एवं वा? एधादजः शब्विकरणाः, एतेषां विकरणप्रत्ययः शप् इति भवति सार्वधातुकलकारेषु। कम एधादजः शब्विकरणाः। अनन्तरम् उदात्ताः। उदात्ताः नाम किम्? एभ्यः धातुभ्यः यदि आर्धातुकसंज्ञकः प्रत्ययः विहितः भवति तर्हि तत्र इडागमः भवति, उदात्तः। अनन्तरं किं पदम्? अनुदात्तेतः। किं पदम्? आत्मनेपदम् इति। एधादयः कथ्यन्ताः सेटः, क्षम्यतां, सेटः इति वक्तव्यं, सेटः आत्मनेपदिनः इत्यर्थः। अत्र इदं त्यक्तं। शब्विकरणाः एधादयः कथ्यन्ताः सार्वधातुकलकारेषु शब्विकरणाः, आर्धधातुकेषु सेटः, उभयत्र आत्मनेपदिनः, सार्वधातुकेषु आर्धधातुकेषु च। अवगतं वा? हिंदी भाषायां वदामि। ये जो एधादि है कत्थ धातु पर्यंत, ये सारे कौन से गण में पठित है? यदि ये वाक्य भ्वादि गण में पठित है तो इसको शब्विकरणाः, शब्विकरण प्रत्यय होते हैं इनके। कहाँ पर? सार्वधातुकलकारेषु। सार्वधातुकलकारेषु शब्विकरणाः, कॉमा आर्धधातुकलकारों में जो प्रत्यय होते हैं वो क्या इडागम सहित होते हैं या इडागम रहित होते हैं? उदात्ताः। उदात्ताः ये पठित है। तो उदात्त का मतलब क्या है? तो अनुदात्त नहीं है तो उनको इडागम होता है। अगर अनुदात्त है तो इडागम का निषेध करता है। अनुदात्त एकाच उपदेशे अनुदात्तात्, अनुदात्त होना चाहिए इडागम के निषेध के लिए। ये तो उदात्त है तो ये इडागम सहित होंगे। तो एधादि जो कथ्यंत है ये सार्वधातुक लकारों में शब्दीकरण वाले होते हैं, कॉमा आर्धधातुक लकारों में उदात्ताः अतः सेठ होते हैं। ये सारे इडागम सहित होते हैं। तथैव अनुदात्तेतः, अनुदात इनका इत्संज्ञक है, इत्संज्ञा इनका अनुदात है। अर्थात क्या है? ये सार्वधातुक लकारों में तथैव आर्धधातुक लकारों में आत्मनेपद को प्राप्त करते हैं। आंग्ल भाषा all these edhadajaha kathyantaha, because they are told in this gana bhwadi, so they will have shap as their vikarana pratyaya in sardhatuka lakara. What about ardhatuka lakara? Those tas, sya, sich, those pratyayas, will they get idagama or not? Because they are udattaha, edhadajaha kathyantaha udattaha, atah te idagamam labhante. They will have idagama. What is the padam, atmanepadam or parasmanepadam in all the lakaras, sardhatuka and ardhatuka combined? They will have atmanepadam. Why?
बिकॉज दे आर अनुदात्तेतः। एवमेव ज्वरादजः उदात्ताः उदात्तेतः। अस्य विवरणवाक्यं कथं भवति? ज्वरादिगणे पठिताः ये धातवः ते उदात्ताः सन्ति। उदात्ताः नाम किम्? सेट्। उदात्तेतः। उदात्तेतः नाम किम्? उदात्तः इत्संज्ञकः अस्ति। इत्संज्ञा नाम किम्? इत्संज्ञा लोपः जायते। उदात्तेतः अस्ति चेत् तर्हि ते सर्वे परस्मैपदिनः इति। एवं वा? ज्वरादजः सेट् परस्मैपदिनः इत्यर्थः। एवमेव राधाधजः अनुदात्ताः उदात्तेतः। राध इति धातुरस्ति। राध राध साध संसिद्धिः इति। राधधातोः ते गणः केचन धातवः राध इत्यस्मिन् गणे पठिताः। अन्तर्गणः तत्र राधधातुः कीदृशः अस्ति इति चेत् अनुदात्ताः। रा इत्यत्र आकारः अनुदात्तः अस्ति इत्यर्थः। धकारोत्तरः आकारः सः उदात्तः, तस्य इत्संज्ञा भवति। अयम् अनुदात्ताः उदात्तेतः। अनुदात्तः अस्ति इति चेत् एका च उपदेशे अनुदात्तात् इडागमनिषेधः निट्। अतः राधादजः अनिटः उदात्तेतः अतः परस्मैपदिनः। एवमेव पचादजः वहत्यन्ताः अनुदात्ताः स्वरितेतः इति अस्ति। पचादजः एते धातवः वहति अन्ताः, वहति पर्यन्तं गच्छन्ति। ते धातवः कीदृशाः सन्ति? अनुदात्ताः सन्ति। इत्युक्ते इडागमं न लभन्ते इत्यर्थः। एका च उपदेशे अनुदात्तात्। स्वरितेतः। स्वरितः अस्य इत्संज्ञा अस्ति। स्वरितेत् अस्ति चेत् तर्हि स्वरितयितः कर्तव्यप्राये क्रियाफलं क्रियाफले क्षम्यतां कर्तव्यप्राये क्रियाफले आत्मनेपदं परस्मैपदं च। एवं च पचादजः वहत्यन्ताः अनिटः इडागमं न लभन्ते, परन्तु ते उभयपदिनः इत्यर्थः। अवगतं वा? धातुपाठस्य सम्प्रयोगबोधनम्। एतावता भवद्भिः किं किं ज्ञातं सर्वं। यदि धातुः कस्मिन् गणे पठितः अस्ति चेत् तर्हि तत्र सारधातुकलकारेषु कः प्रत्ययः भवति इति ज्ञातं। तथैव आर्धधातुकलकारेषु इडागमः भवति वा न वा इति विषये उदात्तः अस्ति चेत् इडागमः, अनुदात्तः अस्ति चेत् न इडागमः इति ज्ञातम्। अस्मात् धातोः आत्मनेपदं भवति वा परस्मैपदं भवति वा इति जिज्ञासायां किं दृष्टम्? अयम् अनुबन्धः कः अस्ति? ङित् अस्ति वा अनुदात्तेत् अस्ति वा? यदि एषु अनयोर्मध्ये कश्चित् ङकारः अथवा अनुदात्तः इत्संज्ञकः अस्ति चेत् तर्हि अस्मात् आत्मनेपदम् उदात्तः अस्ति अथवा अन्यत् किमपि व्यञ्जनम् तत्र अनुबन्धम् अस्ति चेत् अनुबन्धः अस्ति चेत् तर्हि तस्मात् परस्मैपदम्। यदि स्वरितः इत्संज्ञकः अस्ति अथवा चवर्गपञ्चमः च छ ज झ ञ ञकारः इत्संज्ञकः अस्ति चेत् तर्हि तस्मात् उभयपदम्। एतत् सर्वं ज्ञातम्। अवगतं वा? एवम् अभ्यासार्थम् इदम् एकं ददामि, पुनः अवशिष्टानां श्वः कुर्मः। प्रायेण समाप्तो स्मः। अथ भ्वादजः। भ्वादजः इति गणस्य आरम्भः। भूसत्तायाम् उदात्तः परस्मै भाषः। धातुपाठं पठन् अस्मि। भूसत्तायाम् उदात्तः परस्मै भाषः इति अस्ति। इदानीं सर्वम् आकलयन्तु। अत्र भू इति भागः कः? धातुः। सत्तायाम् इति अर्थः, सत्ता इत्यस्मिन् अर्थे। अथ भू आदजः भ्वादजः। भू सत्तायाम् उदात्तः परस्मै भाषः इति पदविभागः। अर्थः कः? इतः प्रभृति भू आदजः धातवः पठ्यन्ते। अथ भ्वादजः। भूसत्तायां भू इति धातुः सत्ता अर्थे उपयुज्यते। सत्तायाम् इति अर्थभागः। उदात्तः परस्मै भाषः। उदात्तः भू धातु ऊकारः, क्षम्यताम् अयम् ऊकारः। भू इत्यत्र ऊकारः यः अस्ति स उदात्तस्वरः। उदात्तस्वरः इत्युक्ते अयम् ऊकारः उदात्तः अस्ति। उदात्तः अस्ति चेत् तर्हि किं भवति? अयं धातुः सेट् इत्यर्थः। अस्मात् आर्धातुकप्रत्ययस्य इडागमो भवति इत्यर्थः।
अनुबन्धः किमपि नास्ति, तर्हि आत्मनेपदं नास्ति, स्वर उभयपदमपि नास्ति, केवलं परस्मैपदं, परस्मैपदी च उदात्तः परस्मै भाषः इत्युक्तम्। अवगतं वा? लट्लकारे एवं रूपं भवति, भवतः, भवन्ति, भवसि, भवतः इत्यादि। अवगतं वा? अन्यानि उदाहरणानि श्वः समाप्तौ कुर्मः। प्रायेण भवन्तः इदानीं प्रवीणाः अस्मिन् धातुपाठे, धातुपाठस्य सम्प्रयोगे इदानीं भवन्तः ईषदप ऐषदप अपरिसमाप्तो कल्पदेशदेशीयरः इति एकं सूत्रमस्ति। प्रवीणकल्पाः इति, प्रवीणकल्पाः नाम प्रावीण्यं किञ्चित् गुणमस्ति, अन्यत् सर्वम् आगतम्। अस्तु, प्रश्नाः सन्ति वा? केवलं जी इति अस्ति कश्चित्, वदतु कृपया। मम धातुपाठः स्वरसहितः धातुपाठः उपलभ्यते वा गिरिजा? इदानीं भवन्तः इदानीम् अस्मिन् सर्वे प्रवीणाः जाताः। एकं धातुपाठं स्वीकुर्वन्तु, तत्र स्वरः अस्ति वा न वा इति पश्यन्तु। यदि स्वरः नास्ति तर्हि कृतार्थं मन्यन्तु आत्मानम्। इदानीं पठितं तत्र प्रयोगं कुर्वन्तु। यदि स्वरः तत्र न पठितः अस्ति चेत् तर्हि इदानीं तत्र वाक्यं पश्यन्तु। उदात्तः परस्मै भाषः, उदात्तः अस्ति, कुत्र उदात्तः? चिह्नितव्यः, तत्र उदात्तं तत्र चिह्नयन्तु। स्वरिते यतः इत्संज्ञा यदि सानुनासिकः अस्ति चेत् तर्हि तत्र स्वरितं योजयन्तु। एवं भवन्तः एव कर्तुं शक्नुवन्ति इदानीं। क्वचित् स्वरसहितः पाठः शक्यते लब्धुं, क्वचित् पुस्तकेषु तथा इदानीं न मुद्रिताः। स्वरसहितः पाठः बहुत्र इदानीं न मुद्रितमस्ति, मुद्रितः अयं पाठः। क्वचित् लभ्यते, सर्वथा नास्ति इति न, क्वचित् लभ्यते क्वचित् न लभ्यते। न लभ्यते चेत् तत्र निराशा न भवेत्। भवन्तः एव इदानीं तत्र स्वरं तत्र योजयितुं पारयन्ति। अन्यत् सर्वं तत्र दत्तं भवति वा? यतोहि तद् वाक्यं तु सर्वत्र अस्ति एव। उदात्तः परस्मै भाषः, उदात्ताः उदात्तेतः, अनुदात्ताः स्वरितेतः, एतत् सर्वं तत्र पठितमस्ति खलु। द्विसहस्राणां न कर्तुं शक्यते चेत् किञ्चित् किञ्चित् धातूनामपि कर्तुं प्रयत्नं करोमि। एकस्मिन्नेव दिने सर्वं न कर्तव्यं, प्रत्येकं दिने धातूनां 20 धातूनां दशानां धन्यवादः। एवं कृत्वा कृपया करोतु, तेन अभ्यासः भवति। पठितम् इदानीम् अद्यत्वे पाठः कथम् अस्ति इति चेत् अध्यापकः पाठयति, तस्मिन् दिने पुस्तकम् उद्घाटयन्ति, अध्यापकः पाठसमाप्तिः इति वदति, अनन्तरं पिहितं भवति। यदा पुनः अध्यापकः साक्षात् पुरतः आयाति तदा एव पुनः पुस्तकम् उद्घाटयन्ति जनाः। एवमस्ति, तथा मास्तु। इदं यत् पठितम् एतावत्पर्यन्तं भवद्भिः किं कर्तव्यं? दिस् इस् टु आल्। अभ्यासार्थं धातुपाठं स्वीकुर्वन्तु, धातुपाठं पुस्तकं स्वीकुर्वन्तु। स्वरः अस्ति चेत् सन्तोषः, स्वरः नास्ति चेत् इदानीम् अभ्यासरूपेण मेक् दिस् एस् अ प्राक्टिस्। तत्र स्वरं योजयन्तु भवन्तः। उदात्तः कुत्र अस्ति, अनुदात्तः कुत्र अस्ति, इत्संज्ञकः सानुनासिकः अस्ति वा न वा इति पश्यन्तु। सानुनासिकमस्ति वा इति पश्यन्तु। सानुनासिकः अस्ति चेत् सः गच्छति एव। अनुदात्तेत् तर्हि स एव भवति, उदात्तेत् स एव भवति, सानुनासिकः एव भवति। एवं भवतु। राजू। Namaste. Am I audible? Sure. One question I have is like from Itsangya, we are able to figure out Atmanepadi or Parasmepadi based on whether it is Itsangya is happening for Swarit or Udat or Anudat and all. But how about the remaining things? Like for example, if you take Dukrikaran Dhatu, there do ka Itsangya ho raha hai. Similarly, Tuosh mein tu ka Itsangya ho raha hai. Similarly, Gamlurgato mein ru ka Itsangya ho raha hai. Where exactly all these things are actually used? I mean, जिनका संज्ञा हो रहा है। हाँ, तो उसके लिए एक और कोर्स होने वाला है। ओके। तो ये जो डू का इत्संज्ञा होता है, डू जो इत्संज्ञा खोज कर चला जाता है, उसका एक और प्रयोजन है। प्रत्यय लाने के लिए जिन जिन धातुओं के डू इत्संज्ञक है, उन धातुओं से एक
प्रत्यय होने वाला है। ओके, स्पेशल प्रत्यय होगा। द्वितो ओके थुच। टू इथ है ओके तो अथुच प्रत्यय, डू इथ है तो त्रि प्रत्यय, पक त्रिमम आदि। हाँ, सो कुछ प्रत्यय विशेष विहित है उन धातुओं से, इस कारण। ओ okay, so in हाँ Tigant it is not useful, but other than हाँ, Tigant for अन्यत्र other अन्यत्र pratyas. सत्यम Oh, सत्यम। okay, हाँ okay, got it, yeah. Thank you. धन्यवाद धन्यवाद। शंकरी रमेश इति अस्ति कश्चन। नमस्ते महोदय। नमस्कारः। आम्, मम अवगमनम् एवमस्ति, प्रत्ययाः एव सार्वधातुकम् अथवा आर्धधातुकम् इति संज्ञां लभन्ते इति, साधु वा? सत्यं साधु साधु। मम किन्तु सार्वधातुकं तत्र धातोः सम्बन्धः इति न भवति वा? नाम सार्वधातुकं कदा भवति? धातोः विहितस्य प्रत्ययस्य सार्वधातुकम् इति संज्ञा, धातोः विहितस्य प्रत्ययस्य आर्धधातुकम् इति संज्ञा। गणप्रत्ययाः उ विहाय अन्य गणप्रत्ययाः सार्वधातुकसंज्ञां लभन्ते। सत्यम्। एवं तत्र लकारेषु लट् लङ् लोट् विधिलिङ् चत्वारः एव सार्वधातुकलकाराः, अन्ये षड् अपि आर्धधातुकलकाराः इति। सत्यं सत्यम्। तत्र नाम्नः सम्बन्धः अस्ति वा? धातुकम् इति सार्वधातुकं मम एवं क्लेशः वर्तते, सर्वेषां धातूनां तथा किमपि। तथा न सार्वधातुकम् इत्यत्र तत् पूर्वाचार्याणां संज्ञा। पाणिनेः पूर्वं व्याकरणशास्त्रं बहुभिः रचितमासीत्। ऐन्द्रम्, आपिशलं, काशकृत्स्नम् इति कृत्वा ते सर्वे अपि तत्र आर्धधातुकं सार्वधातुकम् इति व्यवहारं कुर्वन्ति स्म पूर्वं, पाणिनेः पूर्वं। तर्हि तत्र सूत्रकारः तान् गौरयितुं, गौरवं कर्तुं सः किं करोति? ताः याः संज्ञाः वर्तन्ते पूर्वं वर्तन्ते स्म, ताः एव संज्ञाः अत्रापि निर्दिशति। उदाहरणार्थम् एकवचनं, एकवचनं, द्विवचनं, बहुवचनं, पुरुषाः, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः, विभक्तिः इत्यादिकमस्ति खलु? एताः संज्ञाः सन्ति। दीस् आर् संज्ञाः, दीस् आर् नेम्स्। These were the names which were used before Panini. So in order to respect those people who have tried to write this Vyakarana Shastram, Panini continues the same names even in his Shastra. So नाम्नः अर्थं तस्य पुरतः अन्वर्थम् अस्ति वा? सर्वधातुभ्यः विहिताः सार्वधातुकं न, तथा न। तथैव अर्धधातोः विहितः अतः आर्धधातुकं, तथा न। तथैव चिन्तितं मया, मम क्लेशः तथा न। धन्यवादः महोदय, बहु अद्भुतं। किञ्चित् मम न्यूनं ज्ञानम् अस्ति, किन्तु भवतः चिन्ता न। बहु सम्यक् अवगम्यते। पौनः पुण्येन। धन्यवादाः। धन्यवादः। जयराम महाभागः। नमस्ते आचार्य। नमस्कारः। तत्र डुदाञ् इति धातुः अस्ति, तत्र दा इति उपदेशे दा इति रूपम् अस्ति, तस्य धातोः अत्र आ इति शब्दः तु अनुदात्तशब्दः अस्ति, अतः तत्र सेट् भवति इति उक्तम्। अनुदातः अस्ति चेत् न इट्, नेट्, सारी नेट्, नैट्, अनिट्। तर्हि डुक्रिञ् इति धातुः अस्ति, तत्र अपि कृ इति शब्दः तु अनुदात्तशब्दः अस्ति, तत्र अनिट् अपि भवति, किन्तु अनिडेव अस्ति। किन्तु लिट् रूपाणि लिट् लकारे एकं विशिष्टं करिष्यति इति भवति। ऋद्धनोऽस्य इति एकं सूत्रमस्ति। अस्तु, स्पेशल् सूत्रम्, अपवादम्। इन् जनरल् अनिट्, लिट् लकारे एव तस्य इडागमः भवति, अन्यत्र न। लिट् लकारे एव अस्ति वा?
अन्यत्र इडागमः नास्ति कृ धातोः कर्ता कर्तव्यं कर्तुं सर्वत्र करितुं करितव्यम् इति नास्ति सत्यं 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 अपि च लृट्लकारे एव तर्हि तद् अपवादं भवति अपि च डुक्रिञ् धातुः तनादिगणे अस्ति खलु तस्य विकरणप्रत्ययः उ इति उक्तं तस्य तत्र तु सार्वधातुक विकरणप्रत्ययः न अस्ति खलु तत्र तनादिगणे तनादिक्रीम्भ्य उहु इति सूत्रम् अयं डुक्रीकरणे धातुः कुत्र पठ्यते कुत्र अस्ति तनादिगणे नास्ति अन्यत्र पठ्यते एवं वा अन्यस्मिन् गणे अस्ति परन्तु कृ धातोः उ प्रत्ययो भवति इति नियमः किन्तु अत्र अष्टाध्यायी.com तत्र तु डुक्रिञ् धातु तनादि धातुः अस्ति इति एवं वा तनादिगणे एव तनादिगणे एव पठितं वा द्रष्टव्यं पुनः पश्यामि वदामि अस्तु अस्तु मम प्रश्नः अस्ति यदि तिङ्क्षित् न अस्ति तर्हि तु ते सर्वे सार्वधातुक प्रत्ययाः न भवन्ति इति तिङ्क्षित् नास्ति चेत् तर्हि सार्वधातुकं न आर्धातुकम् इति अत्र तु तनादिगणे तु उ प्रत्ययः आर्धातुकमेव सार्वधातुकं नास्ति आर्धधातुकमेव अस्ति तर्हि लट्लकारे इडागमः वा इडागम न इडागमः किमर्थं न भवति भवान् एव वदतु कीदृशस्य आर्धातुकस्य इडागमः भवति एकाच् वलादेर् आर्धधातुकस्य वलादिः स्यात् व्यञ्जनादिः स्यात् सत्यं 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 व्यञ्जनादिः नास्ति खलु उ स्वरादिः ओ अस्तु अस्तु अवगतं धन्यवादः अस्तु सम्यक् धन्यवादः पुनीता नमस्कार महोदय नमस्कारः I'm very new to the course and to Sanskrit. No problem. So if my questions are very basic, please excuse me. But I have two questions. One is this ekach anudate that I did not understand very well. So I was going to ask you if you could repeat just explanation. My second part question is, Mahoday, I have a Dhatu Kosha book edited by Medha Michika, where the dhatus, 2 to 3 letters of dhatus have those underline and svarita, anudata, udata. If there are more letters with anudata, how do we determine which one to be considered for for atmanipad? Yeah. Very good, very good, very good. So I'll answer your first part. Okay, sir. So now ekachaha udattaha ekacha upadeshe anudattat. This is sutra. Ekach means what? The dhatu which has only one ach in it. That is called as ekach. Ekaha ach yasya. The dhatu which has one ach. One ach when? After having all the itsanja. Once you remove all the anubandhas, so that which is remaining should have only one ach in it. If this is the case, then all the dhatus are one ach after removing the anubandhas. There are many such dhatus which are anekach. Okay. For example, daridra. Daridra iti dhatu. So you have 3 ach. There is no anubandha at all. All the daridra. All the achs are staying with the dhatu itself. So anekach asti. So there are, after removing the anubandha, the dhatus which remain with ekach, one ach. So they are ekach. And this ekach, this ach nama swaraha, that should be anudatta. Anudatta, a line which is underlined. Adhorekha. So it is called as anudatta. So if this is there, that dhatu, if it gets an ardhatuka pratyaya, that ardhatuka pratyaya will not have a idagama. Ekacha upadeshe anudatta. If this dhatu is udatta by nature, which has no underline,
The adhorekha is nasti. So then that dhatu, if it has an ardhatuka pratyaya, will have an idagama. Okay. Where is this mentioned? Udattaha, or is this udatta, or is this anudatta? It is in the sentence where it says this dhatu ete edhatajaha udattaha anudattetaha udattaha udattetaha udattaha swaritetaha. So this is mentioned there itself in the vakya. So udattaha means after having all the anubandhas, that which is remaining is udatta. Okay, got it. Astu. Now the second question. What was this? Yeah, well, there are some with where the more number of letters have that anudatta or swarita marks. So you have to see that after removing all the anubandhas, make sure that you remove all the anubandhas. So now what you have is the actual dhatu, ekach or anekach. Okay, sir. Both are related somehow. Yes. So now the anubandhas which are going, make sure that the anubandha, if you have a sanonasika ach, and in the sentence you see that it is udattetaha, udattaha ityasya. So this anubandha, this sanonasika which is going, it is taking away the udatta guna of the dhatu. So it is udattet. So if you have an anubandha and the sentence says swaritetaha. So this means this anubandha is not just Chandrabindu, it is also Swarita. Yes. You have a straight Urdhva Rekha. Yes. So this Swarita is gone. Okay. Evam. Thank you. Dhanyavad. Thank you. Astu. Anneshamapi asti va? Chambalalakshmi. Yes, Chambalalakshmi. Maya samyak patitam va? Nama? Namo Namaha Swami. Namaskara. Mine is also very basic only. Udatta and Anudatta itaha. How it will be for the same, sir? Udattaha and? Edadeha katyantaha udattaha anudatta itaha. Kadam bhavati. Udattaha means what? Udattaha means this swara which is after having all the anubandha, after taking out all the itsanya varnaha, that which is remaining, the ach which is remaining is udattaha. Udattaha, okay. That which has gone with the anubandha, with the itsanya. What kind of itsanya has happened? Swaritaha itsanyakaha, udattaha udattet, anudattaha so anudattet. No, sir, in the Radhayaha, Anudatta itaha, Udatta itaha. You don't have udattetaha, anudattetaha. You will not have this. Udattaha, anudattetaha. So, Udatta, Anudattaha first to solne. So, adanala idagama nishetaha, Udatta itaha parasme padinaha. Correct. அது வந்து தாத்து அனுதாத்தம், அதனுடைய ஸ்வரம் வந்து ஸ்வரூபம் வந்து அனுதாத்தம் இருக்கு. சோ அதனால அது அனிட் ஆகும், இடாகமம் வராது. உதாத்தேத், உதாத்தः इत्संज्ञकः अस्ति, गतः अयम्, उदात्तः इत्संज्ञकः गतः, अतः अथवा अनुदात्तेत् अस्ति इति मन्यामि. यदि अनुदात्तेत् अस्ति तर्हि अनुदात्तङ्गित आत्मनेपदம் வரும். அதுக்கு அனுபந்தம் எல்லாம் போனதுக்கு அப்புறம் அது எந்த ஸ்வரம் மீறுறதோ அது வந்து உதாத்தமா இருக்குன்னு சொல்றது சூத்திரம், வாக்கியம். இல்ல நீங்க இந்த போன ஸ்வரம் வந்து அனுதாத்தேத், இல்ல நீங்க அனுதாத்தம் போயிருக்கு. what you have written was radhadayah anudatta itaha udatta itaha anudatta itaha idagama nishedha udatta itaha parasmay padinaha. Is it correct or I have made some wrong? राधादयः अनुदात्ताः उदात्तेतः इति स्यात्, एवं वा? तथा स्यात्. राधादयः अनुदात्ताः and after anubandham it is udattaitah. Okay, so idagama nishedha and parasmay padinaha. Parasmay padi, very good. Okay.
கொஞ்சம் நீங்க சொல்றச்ச ஸ்லோவா சொல்லுங்க சார். வி ஆர் டூ ஃபாஸ்ட். சாரி. வி ஆர் வெரி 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 பேசிக் லெவல் சார். கொஞ்சம் சிலது இதுவரை தெரிஞ்ச பாடம் அப் டு திஸ் லெவல் ஐ வாஸ் ஏபிள் டு மேனேஜ். இனிமேல இருந்து வருதெல்லாம் எனக்கு கொஞ்சம் சிரமமா இருக்கும். ஆகட்டும் ஆகட்டும். So I will try. அயம் அபியாச தோஷः क्षम्यताम्. இல்ல இல்ல உங்களுக்கு யுவர் லெவல் இஸ் வெரி ஹை, மைன் இஸ் டூ ஸ்லோ, டூ ஸ்மால். இல்ல படின விஷயமே சம்திங் டெக்ஸ்ட் கொடுத்துட்டு படிச்சுன்னு வர சொன்னேன்னா ஐ வில் ஜஸ்ட் கோ த்ரூ இட் அண்ட் न अत्र इदं सौकर्यं यत् इदानीं श्रुतं न ज्ञातं तस्य पुनः श्रवणं कर्तुं शक्यते. या रिकॉर्डेड बैच आई एम डूइंग दैट सर. तथा तदस्ति. इदं सौकर्यम् अस्ति. या धन्यवादः. अस्तु अस्तु अस्तु. आचार्य एकः लघु प्रश्नः अस्ति मम. पूर्वस्मिन् स्लैड् मध्ये एधादयः कथ्यन्ताः इति लिखितम्, अपि च पचादयः वहत्यन्ताः. वहत्यन्ताः कथ्यन्ताः इति तत्र वहति इति स्वरूपनिर्देशः. वहति वहति इति रूपं तस्य भवति. वहत्यन्ताः स्वरूपनिर्देशम् इत्युक्ते स्वरूपम् इत्युक्ते वहति इति स्वरूपं आगच्छति खलु तस्य. वहति वहतः वहन्ति इति. तत्र अन्यः कश्चन प्रत्ययः अस्ति. धातुनिर्देशः साक्षात् धातुरूपेण निर्देशं करोति सूत्रकारः. क्वचित् ष्टिप्रत्ययेन निर्देशं करोति. इक्ष्टिपौ धातुनिर्देशे इति. श्वः तत्र लघुरूपेण अहं वदामि. अस्तु अस्तु. भवतु. अस्तु अस्तु. तर्हि सर्वेभ्यः राम राम राम. सर्वेभ्यः नमस्कारः. श्वः अभ्यासः भवति. अभ्यासोत्तरं कक्षां परिसमापयामि. धन्यवादः. धन्यवादः महोदय. धन्यवादः.